अभिवादये, अहमस्मि गवीषद् द्विवेदी। यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। किञ्चित् कालानन्तरं षडूननववादने श्रीहरिकोटातः LVM-3M6 इत्यभियानान्तर्गतं ब्लूबर्ड ब्लॉक 6 इत्याख्यस्य सञ्चारोपग्रहस्य भवेत् प्रक्षेपणम्। इसरो संघटनस्य भवेत् एषा विशिष्टा उपलब्धिः। पश्चिमबङ्गालराज्ये मतदातॄणां समस्याश्रवणार्थं 4,000-अधिकानां सूक्ष्मपर्यवेक्षकाणां प्रशिक्षणम् अद्य प्रभृति। जनवरी मासस्य 5मे दिनाङ्के निर्वाचनायोगस्य भवेत् विशिष्टम् उपवेशनम्। श्रीलंका प्रवासावधौ विदेशमन्त्री डॉ एस जयशंकरः राष्ट्रपतिम् अनुराकुमार दिसानायके इत्येतं प्रधानमन्त्रिणं हरिणी अमरसूरिया इत्येतं च अमिलत्। श्रीलंका पुनर्निर्माणाय भारतेन $45 कोटि मितस्य सहायतोपक्रमस्य प्रतिबद्धता विज्ञापिता। बांग्लादेशे हिंदू युवकस्य हत्यायाः अनन्तरं देशे विरोधः अवलोक्यमानः। भारते अनेकेषु स्थानेषु जातानि विरोधप्रदर्शनानि विदेशमन्त्रालयेन उच्चायुक्तः अस्ति पृष्टः। भारतीय महिला क्रिकेट दलेन श्रीलंका दलं 7 स्तोभैः पराजितं। पञ्चस्पर्धान्वितायां T20 श्रृङ्खलायां भारतस्य 2-0 इत्याङ्कान्तरालेन अग्रत्वम्। सम्प्रति वार्ताः विस्तरेण। इसरो इत्येतत् भारतीयान्तरिक्ष अनुसन्धानसङ्घटनम् अद्य प्रातः 9:15 श्रीहरिकोटातः LVM-3M6 इत्यस्मात् प्रक्षेपास्त्रात् ब्लूबर्ड ब्लॉक 2 इत्याख्यस्य उपग्रहस्य प्रक्षेपणं कुर्यात् इति। अभियानमिदं न्यू स्पेस इंडिया लिमिटेड इत्यस्य संयुक्तराज्यामेरिकादेशस्थितस्य AST स्पेस मोबाइल इत्यस्य च मध्ये जातायाः वाणिज्यिकसहमतेः अन्तर्गतं सञ्चालितं भवति। एतस्य उपग्रहस्य प्रक्षेपणात् पूर्वम् इसरो इत्येतस्य अध्यक्षः तिरुमलास्थिते श्रीवेङ्कटेश्वरस्वामिमन्दिरे पूजार्चनां कृतवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या राष्ट्रपतिभवने आयोजितङ्गते समारोहे 24,200-तमवर्षीयान् राष्ट्रियविज्ञानपुरस्कारान् प्रदत्तवती। इदं हि तावत् राष्ट्रस्तरीयस्य विज्ञानपुरस्काराणां प्रथमं संस्करणमस्ति, यस्मिन् देशस्य प्रसिद्धाः वैज्ञानिकाः शोधसमूहाः सम्मानिताः अभवन्। विज्ञानप्रविधि-नवाचारानुसन्धानक्षेत्रेषु उत्कृष्टं योगदानं कर्तुम् एतेभ्यः जनेभ्यः इदं सम्माननं प्रदत्तम्। समारोहे आहत्य 24 संख्याकेभ्यः वैज्ञानिकेभ्यः अथ शोधदलेभ्यः 4 प्रमुखश्रेणीषु पुरस्काराः प्रदत्तं गताः। तावत् 4 श्रेणीषु एकः विज्ञानरत्नपुरस्कारः, 8 विज्ञानश्रीपुरस्काराः, 14 विज्ञानयुव SSB इत्येताः पुरस्काराः अथ एकः विज्ञानसमूहपुरस्कारः समाविष्टाः सन्ति। एतस्मिन् अवसरे केन्द्रीयमन्त्री डॉ जितेन्द्रसिंहः, वरिष्ठवैज्ञानिकाः, नीतिनिर्मातारः अथ अनेके गणमान्याः अतिथयः समुपस्थिताः अभवन्। एतदनु पुरस्कारविजेतारः केन्द्रप्रशासनं प्रति आभारं प्रकटितवन्तः। ते उक्तवन्तः यत् अनया हि राष्ट्रियमान्यतया तेषाम् आत्मविश्वासः संवर्धितः। सम्प्रति ते देशाय इतोपि समर्पणेन सह कार्यं कर्तुं प्रेरिताः सन्ति इति। अग्रे तैः प्रतिपादितं यत् एतत् सम्माननं राष्ट्रस्तरे अन्ताराष्ट्रियस्तरे च भारतीयविज्ञानक्षेत्राय नवीनां प्रेरणां दास्यति इति। बांग्लादेशे हिन्दूयुवकस्य निर्मम हत्यायाः अनन्तरं ह्यः दिल्ल्यां विश्वहिन्दुपरिषदः अथ बजरङ्गदलस्य कार्यकर्तृभिः अतिमात्रं विरोधप्रदर्शनं कृतम्। आरक्षिभिः सुरक्षाकरणैः सर्वे प्रदर्शनकारिणः दुर्गाबाई देशमुख मेट्रो स्थानकस्य समीपे एव अवरोधिताः आसन्। कार्यकर्तारः च मेट्रो स्टेशन् इत्यस्य समीपे एव एकत्रीभूय बांग्लादेशे हिन्दूनां हत्याक्रमं विरुध्य प्रदर्शनं कृतवन्तः। एतस्मिन् क्रमे विश्वहिन्दुपरिषदः प्रान्तमन्त्री सुरेन्द्रगुप्तः उक्तवान् यत् इदं प्रदर्शनं शान्तिपूर्णमस्ति। अथ एतेन बांग्लादेशप्रशासनाय सन्देशः दीयमानः अस्ति यत् तत्र हिन्दुसमुदाये जायमानेषु अत्याचारेषु प्रशासनं गभीरतापूर्वकम् अवधानं कुर्यात्। एतेन सहैव असौ हिन्दूनां हत्याकर्तॄन् विरुध्य कठोरकार्याचरणार्थमपि पृष्टवान्।
संदेश यही है कि बांग्लादेश की जो यूनूस सरकार है उसको अपने राजधर्म का पालन करना चाहिए। अगर वो अपने राजधर्म का पालन नहीं करती है तो बांग्लादेश के हालात और बिगड़ सकते हैं। उनको लग रहा है कि शायद वहाँ का हिंदू डर करके पलायन कर जाएगा। हमारा वहाँ के हिंदुओं के लिए भी साफ संदेश है कि पलायन नहीं करना है, अपनी ज़मीन अपने अधिकारों के साथ वहीं रहना है और संघर्ष करना है। और हम भारत से जिस भी प्रकार की सहायता उनको चाहिए होगी हम वो सहायता भेजने के लिए कृत संकल्पित हैं। तो हिंदुओं की नृशंस हत्याएं हैं ये वहाँ रुकनी चाहिए। अगर ये नहीं रुकी तो बांग्लादेश का बहुत बड़ा नुकसान होने वाला है। कहीं ऐसा ना हो कि एक बार बांग्लादेश फिर बट जाए। ओडिशा प्रशासनेन नक्सलविरोध्यभियाने महती सफलता समर्जिता। अवधातव्यमस्ति यत् मलकानगिरी जनपदे आहत्य 20 संख्याकाः नक्सलवादिनः आत्मसमर्पणं कृतवन्तः। एते नक्सलवादिनः ओडिशा राज्यस्य आरक्षि महानिदेशकस्य योगेश बहादुर खुरानिया इत्येतस्य समक्षम् आत्मसमर्पणं कृतवन्तः। एतेषु नक्सलवादिषु अधिकाः नक्सलवादिनः केरलपाल एरिया कमिटी इत्यनया सम्बद्धाः आसन्। आत्मसमर्पणक्रमे नक्सलवादिभिः सुरक्षाबलेभ्यः प्रभूतमात्रायाम् आयुधानि अथ विस्फोटकपदार्थाः समर्पिताः। पश्चिमबंगालराज्ये अद्य प्रभृति मतदातॄणां समस्याश्रवणार्थं 4,000-अधिकानां सूक्ष्मपर्यवेक्षकाणां प्रशिक्षणं समारभेत। तावत् जनवरी मासस्य 5मे दिनाङ्के निर्वाचनायोगस्य एतस्मिन् हि सम्बद्धे विशिष्टम् उपवेशनमपि भवेत्। विदेशमन्त्री डॉक्टर एस जयशंकरः श्रीलङ्कादेशस्य यात्राक्रमे तत्रत्यं राष्ट्रपतिम् अनुराकुमार दिसानायके इत्येतं मिलितवान्। मेलनानन्तरं विदेशमन्त्री दितवाः इत्याख्येन चक्रवातेन प्रभाविताय श्रीलङ्कादेशाय प्रधानमन्त्रिणः नरेन्द्रमोदिनः ऐक्यभावनायाः सन्देशं प्रदत्तवान्। एतदनु विदेशमन्त्री स्वकीये एक्स इत्याख्ये जनसञ्चारपटले सहर्षं लिखितवान् यत् सभ्यतागतसम्बन्धानां नेबर फर्स्ट पॉलिसी इत्येतस्याः अथ महासागरलक्ष्यस्य अन्तर्गतं भारतं श्रीलङ्कादेशेन समं प्रत्येकस्मिन् आपत्कालिके क्षणे सुस्थिरमस्ति। एतस्यैव भावस्य फलस्वरूपेण भारतेन चक्रवातस्य दितवाः इत्याख्यस्य अनन्तरं सागरबन्धु इत्येतस्य अभियानस्य अन्तर्गतं प्रथमा मानवीया सहायता सम्प्रेषिता। असौ दुष्प्रभावितस्य श्रीलङ्कादेशस्य पुनर्निर्माणार्थं $400 मिलियन मितस्य राशेः अपि घोषणां कृतवान्। असौ तत्र संसूचितवान् यत् भारतं श्रीलङ्कादेशे शिक्षा स्वास्थ्यक्षेत्रयोः सर्वविधसहायतार्थं प्रतिबद्धमस्ति इति। उत्तरप्रदेशस्य राजधान्यां लखनऊ इत्यत्र चौधरी चरणसिंहवर्यस्य जयन्त्यवसरे कृषकसम्मानदिवस इत्याख्यस्य कार्यक्रमस्य आयोजनम् अभवत्। एतस्मिन् हि कार्यक्रमे मुख्यमंत्री योगी आदित्यनाथः सहभागितां कृतवान्। मुख्यमंत्री तत्र उक्तवान् यत् प्रदेशे कृषिक्षेत्रेण उल्लेखनीया प्रगतिः समधिगता अस्ति। एतेन सहैव असौ विज्ञापितवान् यत् प्रशासनस्य नीतिः यथ योजनानां कारणेन कृषिकर्मणि व्ययः न्यूनः, उत्पादनं च निरन्तरम् अभिवृद्धं जायमानमस्ति इति। नेशनल हेराल्ड इत्येतस्मिन् प्रकरणे प्रवर्तननिदेशालयस्य याचिकानुगुणं दिल्लीस्थितः उच्चन्यायालयः सोनिया राहुल गांधी समेत्य अन्येभ्यः आरोपेभ्यः प्रतिवेदनं प्रख्यापितवान्। अवधातव्यमस्ति यत् प्रवर्तननिदेशालयः एतस्मिन् प्रकरणसम्बद्धे आरोपपत्रे तम् आदेशम् उच्चन्यायालये समानीतवान् यः राउज एवेन्यू न्यायालयेन निराकृतः आसीत्। सम्प्रति एतस्मिन् प्रकरणे आगामि वादश्रवणं 26-2000 मार्च मासे भविष्यति इति। बेंगलुरु नगरस्थेन एस व्यासा इत्याख्येन स्वामी विवेकानंद योगानुसंधान संस्थानेन अनतिचिरम् एव 26तमस्य फ्रंटियर्स इन योग रिसर्च एंड इट्स एप्लीकेशंस इत्याख्यस्य अन्ताराष्ट्रीय योग सम्मेलनस्य आयोजनं कृतम्। सम्मेलनस्य एतस्य विषयः आसीत् पुनरुज्जीवनार्थं चिकित्सा क्षेत्रे योगः इति। अस्मिन् अन्ताराष्ट्रीय सम्मेलने भारतस्य विभिन्नेभ्यः भागेभ्यः अथ 26 देशेभ्यः प्रायः 700 प्रतिनिधयः भागम् अभजन्त। सम्मेलनस्य प्रतिसन्ध्यं सांस्कृतिककार्यक्रमाः अपि तत्र आयोजितं गताः, यत्र भारतस्य समृद्धकलायाः आध्यात्मिकपरम्परायाः च प्रदर्शनम् आसीत्। सम्मेलने योगायुर्वेद प्राकृतिकचिकित्साधृताः विभिन्नाः प्रदर्शिन्यः अपि स्थापिताः आसन्। सम्मेलनमिदं योगं पुनरुज्जीवनाय चिकित्सारूपेण संस्थापयितुं महत्वपूर्णं स्थानं वहति। अयं प्रयासः आधुनिकचिकित्सा भारतीयज्ञानपरम्परयोः सेतुः इव विद्यते।
एतस्मिन् सन्दर्भे पद्मश्री पुरस्कार सभाजितः डॉक्टर HR नागेन्द्रवर्यः अथ IIT मण्डी इत्येतस्याः संस्थायाः निदेशकः प्रोफेसर लक्ष्मीधर बेहरा वर्यः स्वकं कथ्यं प्रकाशितवन्तः। संयुक्तराष्ट्रमहासचिवः एंटोनियो गुटेरस इत्यसौ बांग्लादेशे वर्धमाने हिंस्राचरणे चिन्तां प्रकटितवान्। अनतिचिरं जातानि आक्रमणानि अथ हिन्दूनाम् अवैधरीत्या सामूहिकहत्याक्रममालक्ष्य असौ चिन्तां प्रकटितवान् अथ उक्तवान् यत् अल्पसंख्यकानां रक्षणं नितान्तम् आवश्यकमस्ति। पूर्वप्रधानमन्त्रिपदासीनायाः शेख हसीना इत्येतस्याः पदात् अपसारणस्य अनन्तरं विगतवर्षस्य ऑगस्ट मासतः बांग्लादेशे राजनीतिकास्थिरतायां हिंस्राचरणम् अभिवृद्धमासीत्। अनतिचिरमेव इन्कलाब मंच इत्यस्य प्रवक्तुः युवनेतुः शरीफ उस्मान हादी इत्यस्य हत्या संघर्षः इतोपि अभिवृद्धः अस्ति। मोहम्मद यूनुस इत्यस्य नेतृत्वयुतं प्रशासनं तावत् प्रत्येकं बांग्लादेशवासिनः सुरक्षितान् कुर्यात् इत्थं हि विश्वासं संयुक्तराष्ट्रमहासचिवः प्रकटितवान्। बेंगलुरुनगरस्थेन व्यास इत्याख्येन विश्वविद्यालयेन यः कार्यक्रमः कृतः ततः प्राप्तान् सन्देशान् अत्र पश्यन्तु। We had morning homas, which brings about the dimensions of Pura Mimamsa. And we had Ganpati Homa, Navagraha Homa, then Aisha Homa, Dhanvantari Homa, and Mrityunjaya Homa, in which hundreds of people participated to enjoy the wonderful Vedic recitation. And we had poster presentations, we had top experts with the panel discussions and keynote addresses and all dimensions of that. And in the evening we had a wonderful cultural programs which enchanted the people with such wonderful cultural grandeur. It is a gathering of very seasoned researchers who have come to deliberate on this foundational topic. How can we take the Indian value system, Indian science, which are there in our literature in the form of Bhagavad Gita and allied literature like Yoga Shastra by Patanjali Yoga Sutra, and bring it to science, science of consciousness, science of mind, brain and consciousness together. They will lead us to create a better world. भारतीय महिला क्रिकेट दलेन श्रीलंकादलं 7 स्तोभैः पराजितं। पञ्चस्पर्धान्वितायां T20 शृङ्खलायां भारतस्य 2-0 इत्याङ्कान्तरालेन अग्रत्वमस्ति इति अवधातव्यम्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।